मुदाकरातमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते वदैत्यकं नताशुभाशुनाशकं नमावितं विनायकम् नटेत्रराटिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिज्जरं नटाटिकापदुज्जरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेभवक्त्रवक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनाग्निमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनं सभीषणं धनुञ्जनैर्विभूषणं कपोलदानवारणं भजे पुराणवारणम् निदान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तरं हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्न मादरेण योऽन्वहं प्रजल्पति प्रपातके हृदिस्वरं गणेश्वरम् अरोगतामदोषतां सुसाहिते सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् मभ्युपैति सोचिरात्। जय बोलो गणेश महाराज की।